హలో హాయ్ అండి మారుతి సాహితీ ఛానల్ ప్రేక్షకులకు స్వాగతం సుస్వాగతం అండి అంతా బాగున్నారండి మేమంతా బాగున్నామండి మనందరికీ ఆ గడప ఆశీస్సులు వెళ్ళే వెళ్ళేదా ఉన్నారని మనస్ఫూర్తిగా కోరుకుంటూ ఈరోజు మన మారుతి సాహిత్య ఛానల్లో స్వామివారికి సంబంధించి శ్రీ ఏకదంత స్తోత్రం విందామండి శ్రీ ఏకదంత స్తోత్రం మదాసురం सुशान्तं वै दृष्ट्वा विष्णुमुखासुराः भृग्वादयश्च योगीन्द्रायेकदन्तं समायुः प्रणम्यतं प्रपूज्यादौ पुनस्ते संयुक्ता एकदन्तम् गजाननम् देवर्षयोचिभुः सदात्मरूपम् सकलादिभूतममाैनम् स्वहमचिन्त्यबोधम् अधादिमद्यान्तविहीनमेकम् तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशमभे अनन्तचिद्रूपमयं गणेशमभेदभेदाविहीनमाद्यम् हृदि प्रकाशस्य धरम् स्वधीस्तम् तमेकदन्तं शरणं व्रजामः समाधिसंस्तम् हृदि तु प्रकाशरूपेण विभान्तमेवम् सदा निरालम्बसमाधिगम्यम् तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं प्रकृत्य मायां विविधस्वरूपं सुवीर्यकम् तत्र ददाति यो वै तमेकदन्तम् शरणं व्रजामः यदीयवीर्येण समर्थभूतं स्वमाययाया संरचितं च विश्वं तुरीयगं ह्यात्मकवित्तिसंज्ञम् तमेकदन्तं शरणं व्रजामः

शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुप्तिसंज्ञम् रचितं जगद्वै समानरूपं तथैकभूतं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमाधौ तमसाविभातम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टम् सुसूक्ष्मभावं जगदेकसंस्थम् सुसात्विकं स्वप्नमनन्तमाद्यम् तमेकदन्तं शरणं वज व्रजामः तत्स्वप्नमेवं तपसा गणेश सुसिद्धिरूपं विविधम् भूवा सदैकरूपं कृपया च ते अत्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन सदा हृदिस्ता सुसृष्टं जगदं शरूपं विभिन्न

तदेव सृष्ट्या प्रकृतिस्वभावादन्तरे त्वं च विभासि नित्यं दियः प्रधाता गणनाधयेक स्तमेकदन्तं शरणं व्रजामः सर्वे ग्रहाभानि यदाज्ञयाच प्रकाशरूपाणि विभान्ति के वै भ्रमन्ति नित्यम् स्वहि स्वविहारकार्यातमेकदन्तम् शरणम् व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः स्वदाज्ञया संहारको हरो वै त्वमेकदन्तं शरणं व्रजामः यदा ज्ञया भूस्तु जले प्रसंस्था यदाज्ञयापः प्रवन्ति नद्या स्वतीरसंस्थश्च कृतः समुद्रा तमेकदन्तं शरणं व्रजामः यदा देवगणादिविस्था यच्छन्ति वै कर्मफलानि नित्यं यदा ज्ञया शैलगणास्थिरा वै तमेकदन्तं शरणं व्रजामः यदा अग्नयाया धरो वै यदा अग्नयाया मोहदेव कामहा यदा अग्नयाया कालधरो र्यमचा तमेकजनतम शरणम् व्रजा महा वाति विभाति वायुर्दयाद निर्जटरादिसंस्थः यदाज्ञेदं सचराचरम् च तमेकदन्तं शरणं व्रजामः तनन्तरिक्षं स्थितमेकदन्तं त्वदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृतिबोधकं त्वां तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन साध्यं प्रकुर्वतेकहस्तवने समर्दः अतः प्रणामेण सुशुद्धिदोऽस्तु तमेकदन्तं शरणं ्रजामः गृत्समनौ वाच एवम् स्तुत्वा गणेशानाम् देवाः सौनयः प्रभुम् तूष्णीम् भावं प्रपद्यैव न तु ननृतुर्हर्ष संयुताः स प्रीतात्मा देवर्षीणाम् सवै न वै एकदन्तो महाभागान् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नास्मि सुराः सर्षिगणाः खलु वृणत्वं वरदाहम्भो दास्यामि मनसीप्सितम् भवत्कृतम् मदीयं यत् स्तोत्रम् प्रीतिप्रदम् च तत् भविष्यति न सन्देह सर्वसिद्धिप्रदायकम् यज्जरिच्छति तत्तत्त्वयि प्राप्नोति स्तोत्रपाठकः पुत्रपौपुत्रादिकम् सर्वम् धनधान्यकम् गजाश्वादिकमत्यन्तम् राज्यभोगादिकम् ध्रुवम् भुक्ति च योगम् वै लभते शान्तिदायकम् मारणोच्चाटनादीनि राज्यबन्धादिकम् च यत् पठताम् शृणु शृण्वत्ताम् ऋणा भवेत् तद्बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतिम् पठेद्वै हृदिमाम् श्रुत्वा दिनानि द्वेकविंशतिम् न तस्य दुर्लभम् किञ्चित् त्रिश्लोकेषु वै भवेत् असाध्यम् साधयेन्मर्त्य सर्वत्र भवेत् नित्यं यः पठति स्तोत्रम् ब्रह्मीभूतः स वै नरः तस्य दर्शनतः सर्वे देवा पूता भवन्ति त एवम् स्य वचः श्रुत्वा प्रहृष्टा महर्षयः ऊचुः सर्वे करपुटैर्भक्त्या युक्तागजरणम् इति श्री श्रीमुग्गलपुराणे एकदन्तचरिते पञ्चपञ्चाशत्तमाध्याये श्री एकदन्तस्तोत्रं एक सम्पन्नम् స్వామివారి ఆశస్సులు మనందరికీ ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈరోజు మన మారుతి సాహితీ ఛానల్లో స్వామివారికి సంబంధించిన ఈ స్తోత్రం మీ అందరికీ నచ్చినట్టయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి ఈ ఛానల్ మీ అందరికీ స్వామివారి ఆశీస్సులు ఎల్లవేళలా మనందరికీ ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ మీ మారుతి సాహితీ ఛానల్ అండి